Okay. So now you can start, baby. ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम्। उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं नास्मगमः पाता नैतत्त्वय्युपपद्यते शुद्धं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन येषु प्रतियोत्स्यामि भूयार्हावरिसूदन कुरु न हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीह लोके। Attvartha. See, you have to say complete it. Last line, Hatvartha. Huh? हत्वार्थकामांस्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदिग्धान्। Okay, baby. You should not stop anywhere in between. Okay. Kshudram Hridaya Durbalam I said, and now Hatvartha Kamanstu I said. Two places. That means you will have to again chant. So you please wait. I'm going to ask you. We are going to chant till I don't have to say anything and you are saying fully. Okay. So please wait. Hari Om Vish, Hari Om Arin. Vish, you can start your verses. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तत् कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम्। उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं नास्मगमः पार्थ नैतत्त्वय्युपपद्यते शुद्धं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन कुरुहत्वा महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपि आलोके हत्वार्थकामांस्तु कुरु इहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। Good. Wish all is good, but I'm going to make you chant again. What we need is we have to hold our hands continuously like this, and we need to be little more louder. But you take rest. Go to Arin, and then I'm going to come back. Arin, Hari Om, darling, all ready and set for the Hello. competition. Hari Om, darling. So what time you have to go? I think 2:30 afternoon. Okay, fine. Let's start by you. Go ahead. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तं तथा कृपयावेशम् अश्रुपूर्णाकुलेक्षणं विषिदन्तमिदं वाक्यम्। उवाच मधुसूदनः श्रीभगवानुवाच कुटस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन
क्लैब्यमास्मकमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्थिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं साङ्ख्ये सांख्ये no, घोरं संख्ये कथं भीष्ममहं सङ्ख्ये घोरं च मधुसूदन शुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरुः स्वाहि महानुभावान् श्रेयो भुक्तुं भिक्षमपीह लोके तत्त्वार्थकामां गुरुमुहैव पुञ्जीय भोगान् सुविरप्रदिग्धान् चैतद्विद्मः न चैतत् चैतद्विद्मः कतरन्नो वरीयः तद्वाचेन्मयति स्वादोचरि तानेव हत्वा न जीविषामः एव स्थिताः प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां पूर्णसम्मूढचेताः श्रेयस्यां निश्चितं ब्रूहि तन्मे शिष्यस्ते कौशाति मां त्वां प्रपन्नम् चित्तपश्यामि ममापनुद्यात् तच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नं हृतं राज्यं सुराणामधिचाधिपत्यम् सञ्जय उवाच एवं उक्त्वा ऋषिकेशं गुडाकेशः परन्तप तयोत्सैति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोरुभयोर् cannot do योरुभयोर्मध्ये तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वचोचस्त्वं प्रज्ञावादांश्च भाषते गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं चातुनासं न त्वं नेमे जनाधिपाः निचैव न बहिष्टामः सर्वे वयमतः परम् देहि साधेः कौमारं यौवनं जरा तथां देहान्तरप्राप्तिः सीदस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय तोष्णसुखदुःखदाः आगमापायिनो नित्य साम्प्रतिक्षस्व आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः सांस्थितिक्षस्व no, not sta ta आगमापायिनो नित्याः तां स्थितिक्षस्व आगमापायिनो नित्याः आगमापायिनो नित्याः हम्म, सांस्थितिक्षस्व भारत आगमा यं हि न यौ हि न व्यतयन्ते ते तेषां पुरुषर्षभ समदुःखसुखं धीरं सौम्यतत्त्वाय कल्पते आसतो विद्यते भावः विद्यते not विद्यते विद्यते आसतो विद्यते भावः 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 नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः वनयोस्तत्त्वदर्शिभिः दर्शिनो दर्शि द अल्प प्राण वनयोस्तत्त्वदर्शिभिः अन्तवन्त अविनाशी अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तर्णे देहाः नित्यस्योक्ता शरीरिणः नाशिनो प्रमेयस्य तमसुद्युज्युस्व भारत अस्माद्युध्यस्व
तस्माद्युध्यस्व भारत Hmm. या एनं वेत्ति हन्तारम् Hmm. यश्चैनं मन्यते हतम् उभौ Hmm. तौ विजान्यतः Hmm. नायं हन्ति न हन्यते Hmm. जयते प्रीतिर्न कदाचित् नायं Hmm. भूत्वा भविता वा न भूयः Hmm. अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे Good. After that, what you say? Hari Om, Shri Guru Bhyo Namaha, Hari Om, and stop. Hmm. हरि ओम श्री गुरुभ्यो नमः हरि ओम Okay, I'm going to come back to you. I have to ask you again, so please wait. Aradhya, let us finish yours now. Final one, huh? Join your hands, sit straight. Okay. Final loud. ओम श्री परमात्मने नमः ओम श्री परमात्मने नमः अथ द्वितीयोऽध्यायः सांख्ययोगः संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः पूर्णः त्वा उवाच मधुसूदनः श्री श्रीभगवानुवाच कुतस्त्वाकस्मामिदं पुनः ऋषे कुतस्त्वाकश्मलमिदम् विषमे bring your mind over here. Your mind is wandering again, Aradhya. समुपस्थितम् Hmm. Anarya. अनायादुष्टमस्वर्ग्यम् Hmm. अकीर्तिकरमर्जुन क्लैब्यमास्मगमः Hmm. पाता Hmm. नैत्वयुपपद्यते Hmm. क्षुद्रं हृदयदौर्बल्यं Hmm. त्यक्तोत्तिष्ठ परन्तप Hmm. अर्जुन उवाच कथं भीष्ममहं सङ्के Hmm. द्रोणं च मधुसूदन Hmm. गुरूणः Ishubhi. इषुभिः प्रतियोत्स्यामि Hmm. पूजार्हावरिसूदन Hmm. Hmm. Guruna. पुनः त्वा हि Hmm. महानुभावान् Hmm. श्रेयो भोक्तुं वैक्षमपि तीह लोके Hmm. Tatvartha. हत्वार्थकामांस्तु गुरूनिहैव Hmm. पुञ्जीयभोगान् रुधिरप्रदिग्धान् Very good, my darling. Very good. Just when you stop, say Hari Om. हरि ओम शान्ति Hari Om, darling. Go and play and come. If you have some more mood balance, I'll take you in the end. Padmini ji, you can hang on over here for some time. I can take yours also after all the kids are over. Harshaji, I will join at 4 o'clock. No problem for Okay. me. I can Okay. return home by 4. She had Okay. slot at 3 o'clock. Okay. Fine. Bless you abundantly, Aradhya. Okay, chant very well. Keep a smile on your face. Okay, loads of love to you. Hari Om, darling. हरि ओम Hari Om. Okay, so now Thank let you. us Thank you, finish. Harshaji. Thank you. If she has mood, you can join back in another 5-10 minutes if she has mood. Okay. Yeah. Okay. Actually, it depends on time. Once in a while, she is chanting very well. I Hmm. don't know how See, she will first round she perform. did well. Don't worry. Yeah. Don't worry. Leave it. They will do good. It's, When the occasion comes, they rise. Don't worry at all. okay. Thank you. Thank Okay. you. Wish, Thank let's do yours. Finish your five. Very nice. I want loud voice. I don't want your hand to move. I want your body straight, neck straight, and hand should be below the chin. It cannot cover your mouth. Okay. Start. plus
So I should, Sorry, I didn't understand, darling. Say again. I have a metal flask, so I want to go a bit fast. Okay, fine. Go ahead. But do it nicely. Join your hands. Sit straight. Hmm. Om Shri Paramatmane Namaha Atadvitiyodyayah Sankhya Yogaha Sanjaya Uvacha Tantata Vipayavishtam Ashvapurna Kulekshadam Vishidandamidam Vakyam Uvacha Madhusudanaha Shri Bhagavan Uvacha Bhutastha विषमे समुपस्थितम् अनायजुष्टमसत्यम् अकीर्तिकरमर्जुना त्रैव्यमात्मगमपार्थ नैतत्त्वयुपपद्यते शुद्धं हृदय दौर्बल्यम् रक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये योनं च मधुसूदन शुभिप्रतियोत्स्यामि विसूदन गुरु महत्ता महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपि आलोके हत्पार्थकान् सुगुरुर्विहैव पुञ्जी यभोगान् उदिरपरिक्तान् Hari Om, say. Hari Om. So when you finish in that competition, right? When you say Bhunjiya Bhogan Rudhira Pradigdhan Hari Om, like that you should say to judges. Okay, and then start. Well done. You are well prepared, darling. Loads of best wishes to you. Loads of Krishna blessings on you. You will do very well. Okay. Keep smiling. Don't become serious and always chant louder. And whenever that bha comes, na bhoktum bhaikshyamyapiha bhagavan, stress over there harder. Okay. Bhunjiya, bhogan. You can stress harder over there. Okay. Loads of love and blessings to you. All the best. Hari Om, darling. Hari Om. Hari Om. Samarjun, my little one, are you ready? Yes. So Vish can go now. Okay. Three. Yes, you are ready, Samarjun? Let's start. Om Shri Paramatmane Namaha अथ द्वितीयोऽध्यायः साङ्ख्ययोगः Eyes down. Okay, don't worry. You're focused. सञ्जय उवाच तन्तता उपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् ऋषिदन्तमिदवाक्यम् उवाच मधुसूदनः You can close your eyes and chant, darling. If your eyes are hurting, close your eyes and उवाच कुतस्त्वाकस्मलमिदम् सुमेधमुपस्थितम् अनायदृष्टमस्मक्यम् अकीर्तिकवमर्जुन त्रैव्यमात्मकमपार्थ नैतद्वैयुपपद्यते रत्वं हृदयदौर्बल्यं त्यक्तोत्तिष्ठपवन्त अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये योनं च मधुसूदन यशुभिप्रतियोत्स्यामि उत्साहविसूदन पुनः त्वयि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपि लोके हत्वार्थकामास्तु गुरुर्विहैव भुञ्जीय भोगान् प्रतिवप्रदिग्धान् Hari Om. Ending with Hari Om. Very well done. Very well done. But in front of judges, are you going to chant at this speed? So you should No. reduce little speed. How you will No. say, let us do one practice of slow. One- Kutastvakashmalamidam. Do in this speed. Join your hands. Say in this speed. Kutastvakashmalamidam. कुतस्त्वाकाशफलमिदम् श्रमेशमुपस्थितम् अनायदृष्टमस्वाक्यम्
अक्षितिकवमर्षण दैव्यमात्मकमपाब्ध नैतत्त्वैयुपपद्यते श्रुत्वं हृदयदौ पर्यं चक्षुतिष्ठपवन्तप अर्जुन उवाच कथं भीष्मसुखे द्रोणं त्वमधुसूदन यशुभक्षति योत्स्यामि भूताहारविसूदन पुनः त्वा हिमान् श्रेयो भोक्तुं वैक्ष्मपि हलोके हत्वा तकामांस्तु भूनियैव भुञ्जे भोगान् उदिवपुतिकान्. Excellent, excellent. No. Well done. Hariom, darling. So say slowly only, right? It should be slow and it should be loud. Okay. You have done very well. Loads of best wishes. May Krishna's blessing shower on you. And you do very well in the competition. All the best, my dear child. Hariom, darling. Hariom. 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 Okay, come. Kriyansh, at what time is your competition? 4:30. 4:30. And Sahana, yours? 5 o'clock. 5 o'clock. Okay, at same batch. Fine. So Arin also has to finish. Let's do now first. Arin, I'm going to come back with you. I hope you're practicing with them as well. Okay, now? Because they also are going to be in your same batch. So please practice. Whenever I ask one person, it is applied for others also. One by one we will do and then you can go. Okay, so Kriyansh, let's first start with you. Slow. In the way you are going to do in the competition, keeping spine straight, head straight, good facial expression, join your hands right under the chin. It cannot cover your mouth. ॐ श्री परमात्मने नमः अथ द्वितीयोऽध्यायः सांख्ययोगः संजय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच Guruna hatva. गुरो न हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि हलोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरक्तदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तमुवाच हृषीकेशः रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादौश्च भाषसे गतासो न गतासोंश्च नानुशोचन्ति पंडिताः देहिनोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तांस्तु तिक्षस्व भारत अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तैमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य Again. अनाशिनो प्रमेयस्य. So don't say she, no. Don't stress on that she. Keep it short. Anashino, shino. अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनौ वेत्ति न जायते म्रियते वा कदाचित्
नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे. Excellent. After that, Hari Om. Stop at Hari Hari Om. Very well done. Excellent. Very well prepared. Good composure, good speed. Keep the speed only. But you do two more rounds with Sahana and Arin. So maybe I might ask something different. So you are prepared in that different aspect. Okay. Arin, are you ready now? Mute. Okay. Let's start. Utastva. पुटस्त्वाकश्मलमिदं विषमे One समुपस्थितं. minute. Can you do your camera a little down so that I can see your joint hand? And still more down? Okay. Now you join your hand so that I see. Okay. Kutastha. पुटस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम्. Upasthitam, so you say. समुपस्थितम् Thitam, no. You're saying samupasthitham. You say samupasthitam. समुपस्थितम् Ah. अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यं मास्मगमः पार्थ नैतद्वैयुपपद्यते क्षुद्रं हृदय दौर्बल्यं Prapashyami. प्रपश्यामि ममापनुद्यात् यच्छोकमच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपात्नमृद्धं राज्यं सुराणां विचाधिपत्यम्. संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप प्रयोज्य. Evamuktva hrishikesham. Go slow. एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्यति गोविन्दम् उक्त्वा Natvevaham. नत्वेवाहं चातुनासं न त्वं नेमे जनाधिपाः Janadhidha Mahaprana. जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्. देहिनोऽस्मिन् यथा देहे Matra sparshastu. मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः. Shitoshna sukha dukha. शीतोष्णसुखदुःखदाः. Not sukha, not sukha. Sukha, kha mahaprana. Shitoshna. Sukha. सुखदुःखदाः. Do no, do alpa prana. Su alpa, su kha mahaprana. Do alpa prana. Kha mahaprana. Sukha dukkhadaha. सुखदुःखदाः. Go ahead. आगमापायिनो नित्याः सांस्कृतिक्षा स्वभारतम्. Not some. I corrected you in the earlier one. Tam. Sir is not there. Tam stitikshasva. सांस्कृतिक्षा स्वभारत. Yamhina. यम्हि न व्यतयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते. Antavanta. अन्तवन्त मे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तमसुद्युध्यस्व भारत. Tasmadyudhyasva. तस्माद्युध्यस्व भारत. य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजान्यतः नायं हन्ति न हन्यते. न जयते म्रियते Jayate. जायते म्रियते कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे. Say हरि Hari ओम Om. गुरुभ्यो नमः. हरि ओम.
Well done, my dear. Well done. Excellent. All the best to you. You have prepared well, but keep revising till you go. See all those Tasmad Yudhyasva Bharata is then at 18. Just try that once more. Okay. Loads of love and blessings on you. May Krishna be with you. Do your competition very well, Aryan. So now we have Sahana, both of you, but practice with Sahana as well before you go. Sorry. Is there a mic in the competition? No, there won't be any. You and the judges alone will be there. And probably one of your parent would be allowed if you want to take any video of your chanting. So that's allowed. Okay. Sahana, ready? Hari Om, darling, all the best to you, Harin. But wait to finish Sahana's chanting so that you are also practicing with her. Okay. Sahana, let's start. Go ahead. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदन। श्रीभगवान् Trudram. क्षुद्रौ हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहो सङ्ख्ये द्रोण Hatvartha. हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतन् Karpanya. कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेत्ताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। Ashochan. अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे। गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः। Yam Hinav. यौ हि न व्यतयन्त्येते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। Yainam. य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतः नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। Excellent, Sahana. Very clean. Very well done. All of you are nicely prepared. I'm happy to see that. Sahana, wishing you all the best. May Krishna's blessing shower on you. Loads of Thank love to you. you. Hari Om, my dear kids. Now all of you can go practice once more, play here and there, relax mind, dress traditionally, put some tika and go. Okay, don't wear any Western outfit. Be very traditional. Always join your hands. Okay, and then only chant. Loads of love to you. All the best. Hari Om. All of you can go now. I'll just spend some time with Hari Om. Agatha. So much. Hari Om. Thank you so much. Thank you, ma'am. Thank you so Hari much. Om. Thanks for helping Thank them. you. Hari Om, ma'am. Thank you. Hari Om, Hari Om. Hari Hari Om. Hari Om, Hari Om. Priyansh. Hari Om, Hari. So cute, you know. Yes, Aradhya, are we ready? Good voice now. Let's start. ओम श्री परमात्मने Wow. नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच
दृष्ट्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यमास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रमृते दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं मधुसूदन इषुभिः प्रतियोत्स्यामि ऊनः हत्वा इषुभिः प्रतियोत्स्यामि. हाँ. इषुभिः प्रतियोत्स्यामि Hmm. पूजार्हा वैसूदन कुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैश्यमपीह लोके हत्वार्थकामां सुगुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Hari Om. हयो Excellent. Oh, darling. This was so cute. You're so nicely chanting. Unbelievable. I'm so proud of you, sweeto. I love your voice. I love that pitch you started off. Everything is fantastic. Do you like this only in front of judges, okay? Wish you all the best. Krishna is with you, hugging you, blessing you so abundantly, darling. Loads of love to you. All the best. You will do very well and come. I'm so sure about it now. Hari Om. हयो Hari Om. All the best.